जपाकुसुमसङ्काशम् काश्यपेयम् महाद्युतिम् तमोरिं सर्वपापघ्नम् प्रणतोऽस्मि दिवाकरम् ददि शङ्कतुषाराभम् क्षीरोदार्णवसम्भवम् न सोमम् शम्भोर्मकुटभूषणम् धरणी गर्भसम्भूतम् विद्युत्कान्तिसमप्रभम् कुमारम् शक्तिहस्तम् तम् मङ्गलम् प्रणमाम्यहम् प्रियङ्गुगुलिका श्यामम् रूपेण प्रतिमम् बुधम् सौम्यं सौम्य गुणोपेतम् तम् बुधम् प्रणमाम्यहम् देवानाञ्च ऋषीणाञ्च गुरुङ्का च न सन्निभम् बुद्धिमन्तम् त्रिलोकेशम् तम् नमामि बृहस्पतिम् हिमकुन्दमृणालाभम् दैत्यानम् परमङ्गुरुम् सर्वशास्त्रप्रवक्तारम् भार्गवम् प्रणमाम्यहम् नीलाञ्जनसमाभासम् रविपुत्रम् यमाग्रजम् छायामाताण्डसम्भूतम् तं नमामिश्चैनैश्वरम् अर्धकायुम् महावीरम् चन्द्रादित्य विमर्धनम् सिंहिका गर्भसम्भूतम् तम् राहुम् प्रणमाम्यहम् पलाश तारकाग्रहमस्तकम् रौद्रम् रौद्रात्मकम् घोरम् तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतम् यः पठेत् सुसुमाहितः दिवा वाय दिवा रात्रौ विघ्रशान्तिर्भविष्यति च भवेद् दुष्वप्रणाशनम् तेषा आरोग्यं पुष्टिवर्धनौ ग्रहनक्षत्रजाः पीडाः तस्कराग्निसमुद्भवाः ताः सर्वाः प्रचमम् यान्ति व्यासो रुदेन सञ्चयः आदित्याय सोमाय मङ्गलाय बुधाय च राहवे केतवे नमः जपाकुसुमसङ्काशम् काश्यपेयम् महाद्युतिम् तमोरिं सर्वपापघ्नम् प्रणतोऽस्मि दिवाकरम् ददि शङ्कतुषाराभम् क्षीरोदार्णवसम्भवम् न मामिशिनम् सोमम् शुम्भोर्मकुटभूषणम् धरणी गर्भसम्भूतम् कुमारम् तम् मङ्गलम् प्रणमाम्यहम् प्रियङ्गुगुलिका श्यामम् रूपेण प्रतिमम् बुधम् सौम्यम् सौम्यगुणोपेतम् तम् तं। बुधम् प्रणमाम्यहम् देवानाञ्च ऋषीणाञ्च गुरुङ्का च न सन्निभम् बुद्धिमन्तम् त्रिलोकेशम् तं नमामि बृहस्पतिम् हिमकुन्दमृणालाभम् दैत्यानम् परमम् गुरुम् सर्वशास्त्रप्रवक्तारम् भार्गवम् प्रणमाम्यहम् नीलाञ्जनसमाभासम् रविपुत्रम् यमाग्रजम् छायामाताण्डसम्भूतम् तम् न मामिश्चैश्वरम् अर्धकायम् महावीरम् विमर्धनम् सिंहिकागर्भसम्भूतम् तं राहुम् प्रणमाम्यहम् पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रम् रौद्रात्मकम् घोरम् तम् केतुम् प्रणमाम्यहम् इति व्यासमुकोद्गीतम् यः पठेत् सुसुमाहितः दिवावाय दिवारात्रौ दिवा रात्रौ नरनारी नरनारीनृपाणम् च भवेद् दुष्वप्रणाशनम् ऐश्वर्यमतुलम् तेषा आरोग्यम् पुष्टिवर्धनौ ग्रहनक्षत्रजाः पीडाः तस्कराग्निसमुद्भवाः प्रशमं यान्ति व्यासोरुदेन संशया आदित्याय सोमाय मङ्गलाय बुधाय च गुरुशुक्रसिनिभ्यश्च केतवे नमः जपाकुसुमसङ्काशम् काश्यपेयम् महाद्युतिम् तमोरिं सर्वपापघ्नम् प्रणतोऽस्मि दिवाकरम् ददि शङ्कतुषाराभम् क्षीरोदार्णवसम्भवम् सोमम् शिम्भोर्मकुटभूषणम् धरणी गर्भसम्भूतम् विद्युत्कान्तिसमप्रभम् कुमारम् शक्तिहस्तम् तम् मङ्गलम् प्रणमाम्यहम् प्रियङ्गुगुलिका श्यामम् रूपेण प्रतिमम् बुधम् सौम्यं सौम्यगुणोपेतं तं तम् बुधम् प्रणमाम्यहम् देवानाञ्च ऋषीणाञ्च गुरुङ्का च न सन्निभम् बुद्धिमन्तं त्रिलोकेशम् तं नमामि बृहस्पतिम् हिमकुन्दमृणालाभम् दैत्यानम् परमम् गुरुम् सर्वशास्त्रप्रवक्तारम् भार्गवम् प्रणमाम्यहम् नीलाञ्जनसमाभासम् रविपुत्रम् यमाग्रजम् छायामाताण्डसम्भूतम् तम् नमामिश्चैनैश्वरम् अर्धकायुम् महावीरम् चन्द्रादित्य विमर्धनम् सिंहिका गर्भसम्भूतम् तम् राहुम् प्रणमाम्यहम् पलाश पुष्प सङ्काशम् तारकाग्रहमस्तकम् रौद्रम् रौद्रात्मकम् घोरम् केतुम् प्रणमाम्यहम् इति व्यासमुकोद्गीतम् यः पठेत् सुसुमाहितः दिवा वाय दिवा रात्रौ विघ्नशान्तिर्भविष्यति नरनारीनृपाणम् च भवेद्विस्वप्रणाशनम् तेषा आरोग्यं पुष्टिवर्धनौ ग्रहनक्षत्रजाः पीडाः तस्कराग्निसमुद्भवाः ताः सर्वाः प्रचमम् यान्ति व्यासो रुदेन सञ्चयः आदित्याय सोमाय मङ्गलाय बुधाय च राहवे केतवे नमः जपाकुसुमसङ्काशम् काश्यपेयम् महाद्युतिम् तमोरिं सर्वपापग्नं प्रणतोऽस्मि दिवाकरम् ददि शङ्कतुषाराभम् क्षीरोदार्णवसम्भवम् न मामिशिनम् सोमम् शम्भोर्मकुटभूषणम् धरणी गर्भसम्भूतम् कुमारम् शक्तिहस्तम् तम् मङ्गलम् प्रणमाम्यहम् प्रियङ्गुगुलिका श्यामम् रूपेण प्रतिमम् बुधम् सौम्यं सौम्यगुणोपेतम् तम् बुधम् प्रणमाम्यहम् ऋषीणां च गुरुङ्काचन सन्निभम् बुद्धिमन्तम् त्रिलोकेशम् तम् नमामि बृहस्पतिम् हिमकुन्दमृणालाभम् दैत्यानम् परमम् गुरुम् सर्वशास्त्रप्रवक्तारम् भार्गवम् प्रणमाम्यहम् नीलाञ्जनसमाभासम् रविपुत्रं यमाग्रजम् छायामाताण्डसम्भूतम् तं नमामिश्चैनैश्वरम् अर्धकायम् महावीरम् चन्द्रादित्य विमर्धनम् सिंहिकागर्भसम्भूतम् तम् राहुम् प्रणमाम्यहम् पलाश तारकाग्रहमस्तकं तारकाग्रहमस्तकम् रौद्रम् रौद्रात्मकम् घोरम् तम् केतुम् प्रणमाम्यहम् इति व्यासमुकोद्गीतम् यः पठेत् सुसुमाहितः दिवा दिवा रात्रौ विघ्नशान्तिर्भविष्यति नरनारीनृपाणञ्च भवेद् दुष्वप्रणाशनम् ऐश्वर्यमतुलम् तेषा आरोग्यम् पुष्टिवर्धनौ ग्रहनक्षत्रजाः नक्षत्रजाः पीडाः तस्कराग्निसमुद्भावाः ताः सर्वाः प्रचमं यान्ति व्यासोरुदेन संशया आदित्याय सोमाय मङ्गलाय बुधाय च राहवे केतवे नमः जपाकुसुमसङ्काशम् काश्यपेयम् महाद्युतिम् तमोरिम् सर्वपापघ्नम् प्रणतोऽस्मि दिवाकरम् ददि शङ्कतुषाराभम् क्षीरोदार्णवसम्भवम् सोमम् शिम्भोर्मकुटभूषणम् धरणी गर्भसम्भूतम् विद्युत्कान्तिसमप्रभम् कुमारम् शक्तिहस्तम् तम् मङ्गलम् प्रणमाम्यहम् प्रियङ्गुगुलिका श्यामम् रूपेण प्रतिमम् बुदम् सौम्यं सौम्यगुणोपेतं तं तम् बुधम् प्रणमाम्यहम् देवानाञ्च ऋषीणाञ्च गुरुङ्का च न सन्निभम् बुद्धिमन्तं त्रिलोकेशम् तम् नमामि बृहस्पतिम् हिमकुन्दमृणालाभम् दैत्यानम् परमङ्गुरुम् सर्वशास्त्रप्रवक्तारम् भार्गवम् प्रणमाम्यहम् नीलाञ्जनसमाभासम् रविपुत्रम् यमाग्रजम् छायामाताण्डसम्भूतम् तम् नमामिश्चैनैश्वरम् अर्धकायम् महावीरम् चन्द्रादित्य विमर्धनम् सिंहिका गर्भसम्भूतम् तम् राहुम् प्रणमाम्यहम् पलाश तारकाग्रहमस्तकम् रौद्रम् रौद्रात्मकम् घोरम् तम् केतुम् प्रणमाम्यहम् इति व्यासमुकोद्गीतम् यः पठेत् सुसुमाहितः दिवा वाय दिवा रात्रौ विघ्नशान्तिर्भविष्यति नरनारीनृपाणम् च भवेद् तेषा आरोग्यं पुष्टिवर्धनौ ग्रहनक्षत्रजाः पीडाः तस्कराग्निसमुद्भवाः ताः सर्वाः प्रचमम् यान्ति व्यासोरुदेन सञ्चयः या। आदित्याय सोमाय मङ्गलाय बुधाय च राहवे केतवे नमः जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापग्नं प्रणतोऽस्मि दिवाकरम् ददि शङ्कतुषाराभम् क्षीरोदार्नवसम्भवम् न मामिशिनम् सोमम् शम्भोर्मकुटभूषणम् धरणी गर्भसम्भूतम् कुमारम् शक्तिहस्तम् तम् मङ्गलम् प्रणमाम्यहम् प्रियङ्गुगुलिका श्यामम् रूपेण प्रतिमम् बुधम् सौम्यं सौम्यगुणोपेतं तम् बुधम् प्रणमाम्यहम् ऋषीणां च गुरुङ्काचन सन्निभम् बुद्धिमन्तम् त्रिलोकेशम् तम् नमामि बृहस्पतिम् हिमकुन्दमृणालाभम् दैत्यानम् परमम् गुरुम् सर्वशास्त्रप्रवक्तारम् भार्गवम् प्रणमाम्यहम् नीलाञ्जनसमाभासम् रविपुत्रम् यमाग्रजम् छायामाताण्डसम्भूतम् तम् नमामिश्चैनैश्वरम् अर्धकायम् महावीरम् चन्द्रादित्य विमर्धनम् सिंहिकागर्भसम्भूतम् तम् राहुम् प्रणमाम्यहम् पलाश तारकाग्रहमस्तकं। तारकाग्रहमस्तकम् रौद्रम् रौद्रात्मकम् घोरम् तम् केतुम् प्रणमाम्यहम् इति व्यासमुकोद्गीतम् यः पठेत् सुसुमाहितः दिवा रात्रौ विघ्नशान्तिर्भविष्यति नरनारीनृपाणञ्च भवेद् दुष्वप्रणाशनम् ऐश्वर्यमतुलम् तेषा आरोग्यम् पुष्टिवर्धनौ ग्रहनक्षत्रजाः पीडाः तस्कराग्निसमुद्भवाः यान्ति व्यासोरुदेन संशया आदित्याय सोमाय मङ्गलाय बुधाय च गुरुशुक्रसिनिभ्यश्च केतवे नमः